ಶಿವಾಸರಂಗ ಪರಕಾಲ ಮುನಿತ್ರಯಾತ ಲಕ್ಷಣಾರ್ಥ ರಕ್ಷಣ ಯದಿದ್ದ ಯುಗಾಗಮಾಂತಂ ಆಚಾರ್ಯ ಭಕ್ತಿ ಪರಿಪೂತ ಮನರ್ಗಶೀಲಂ ಗೋಪಾಲ ದೇಶಿಕ ಮುನಿಂ ಗುರುಮಾಶ್ರಯಾಮಃ ಶ್ರೀಮದೇ ಗೋಪಾಲ ದೇಶಿಕ ಮಹಾದೇಶಿಕಾಯ ನಮಃ ಪರ್ವಾಕೋಟೈ ಶ್ರೀಮದಾಂಡವನ್ ಶ್ರೀ ಗೋಪಾಲ ದೇಶಿಕ ಮಹಾದೇಶಿಕನಿನ್ ಶತಮಾನ ಮಹೋತ್ಸವ ಅಂಗಮಾಹ ಇಂದಿಲಿಂದು ಶ್ರೀಮದ್ ಭಾಗವತ ಸಪ್ತಾಹಂ ரெண்டு சுவாமிகள் இந்த திருநாமங்களிலிருந்து நமக்காக நடத்தி கொடுக்குறா. அதுதான் இன்னையுடைய காரியக்கிரமம். மேலே ஸ்ரீமத் ராமாயண பாராயணம், இன்னைக்கு கிஷ்கிந்தா காண்ட பாராயணம் நடக்கிறது. श्रीमद्भागवते महामुनिकृते किं वा परैः ईश्वरः सद्यो नित्यवन्त्यते प्रकृतिभिः तत्क्षणात् निगमकल्पतरोर्गणितं फलं शुकमुकादमृतद्रवसंयुतं विवत भागवतं रसम् आलयं मुहुरहो रसिकाः भुवि भावुकाः नैमिषे अनिमिषक्षेत्रे क्षयशौनकादयः सत्रं सद्गायलोकाये सहस्रसममासते तयेकदा दुमनयः प्रातर्भूत हुताग्नया सत्कृतं सूतमासीनं भप्रच्छुरुदमादरात् कृषयवोचुः त्वया खलु पुराणानि सेतिहासानि चानघे आख्यातान्यप्यधीतानि धर्मशास्त्राणि अन्युते यानि वेदविदां सृष्टु भगवान् बादरायणः अन्ये च मुनयस्तुते परावरविदो विदुः वेदत्वं तं यतत्सर्वं तत्पदस्तदनुग्रहादि रूयस्निग्धस्य शिष्यस्य गुरवो मुख्यमप्युते तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं त्वं स्वामेकान्तदश्रेयः तन्न संशितुमर्हसि कायेन अल्पायुषः सद्य कदावस्मिन् युगे जनाः मन्दा सुमन्दमतयः मन्दभाग्या विपकृताः भूरीणि भूरि कर्माणि श्रोतव्यानि द्विपादशः अतः साधुत्रयत्सारं समुद्धृत्य मनीषया रुहिणः श्रद्धदानानान्येनात्मा सम्प्रसीदति सूत जानासि भद्रं ते भगवान् सत्त्वदम्पति देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्न शुश्रूषमाणानामर्हसि अङ्ग अनुवर्णितम् यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संस्थितिं घोरां यन्नाम विवशो वृणन्ति ततः सद्यो विमुच्येते यद्विवेति स्वयं भयं यत्पादसंश्रयास्तु चैमनयः प्रसमायनाः सद्य पुनन्ति उपस्पृष्टाः स्वधन्या पूर्णसेवया को वा भगवतस्तस्य पुण्यश्लोके नित्यकर्मणः शुद्धिकामो न शृणुयाति यशक्रिमलापरं तस्य कर्माणि उदाराणि परिगीतानि भूरिः रुहिणः श्रद्धदानानां लीलया ततः कलाः अतत्याहि हरिर्धीमन्नवतारकतः शुभाः लीलाविदधतस्वैरम् ईश्वरस्य आत्मायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छिन्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सकरामेन केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाये क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीनादिग्धसत्त्वेन कथायां सक्षणा हरेः स्वर्णसन्दर्शितो धात्रा दुस्तरं निस्तिकीर्षताम् कलिं सत्त्वकरं पुंसां कर्णधारै वर्णवम् ब्रूहि योगेश्वरे ब्रह्मण्ये धर्मवर्मणि त्वां काष्ठामधुनो वेदे धर्मकं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सुखमुपगते क्वचित् निहत्तुं प्रकृतिमुपेयुषियद्भवप्रवाहः त्रिभुवनगमनं तमालवर्णं प्रविकलगौरवराङ्करं ददाने वपुः अलगकुलावृतानब्जं विजयसखे गतिरस्तु मे अनवद्या
युति तुलगराजो विधुं रविश्वक्कचतुरितश्रमवर्त्यलङ्कृतस्ये मम निशितशरैः विविद्यमानत्वचि विलसत्कवचे अस्तु कृष्णे आत्मा सपदि सखि वचो निशम्य मध्ये निजबलयोर्बलयोरथं निवेश्य स्थितवती परसैनिकायुरक्षणा कृतवती पार्थसखे रतिर्ममास्तु परसैनिकायु अम कणाले साक्षा अर्जुन पेरे बिल्लपटाना परसैनिकायु रक्षणा कृतवती पार्थसखे रतिर्ममास्तु यवहितप्रतनामुखं निरीक्षे स्वजनपदाद्विमुखस्य दोषबुद्ध्या कुमति महरति आत्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु स्वनिगमापहाय मत्प्रतिज्ञामृतमधिकर्तुम् अवप्लुतः रतस्थः धृतरथचरणः अभ्ययापि चलद्गुः हरिरिव गन्तुमिदं हन्तुमिभं गतोत्तरीयः चितविशिकहतः विशीर्णदंशः शतजपरिप्लुतः ततायिनो मे प्रसभमभिससारमद्वदात्तम् सभवतु मे भगवान् गतिर्नुकुन्दः विजयरथकुटुम्बे आत्ततोत्रे धृतहयरश्मिनि तत्श्रियक्षणी भगवति प्रतिरस्तु मे मुमुर्षोः यमिह निरीक्ष्य हता गतास्वरूपम् ललित गति विलास वल्गुहास प्रणय निरीक्षण कल्पितोर्मानाः कृतमनुकृतवत्यः मदान्धाः प्रकृतिमगं किल यस्य गोपवत्वः ब्रह्मचारी ऐष्टिक ब्रह्मचारी प्राणघोर समयं कडसि निमिषं गोपीकुल स्मरिक्रारः कृतमनुकृतवत्यः उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवत्वः मुनिगण नृपवर्य सङ्कुलेन्दः सरसि युधिष्ठिरराजसूये येषाम् अर्गणमुपवेदैक्षणीयः मम ऋषिगोचर एषाभिरत्ना तम् इमम् अहम् अजम् शरीरभाजाम् हृदि हृदि दिष्टितम् आत्मकल्पितानाम् प्रतिदृशमिव नैकधात्वमेकम् समधिगतोऽस्मि विधूत भेदमूढः सुतवाचे कृष्णेवं भगवति मनो वाग्दृष्टिरुक्तिभिः आत्मनि आत्मानमावेश्ये त्वं तस्वासरूपारमति सम्पद्यमानमाज्ञाये विश्वं ब्रह्मनिष्ठले सर्वे बहुभूते तुष्णे वयसमयांसीमर्ते तत्र विन्दुमयोगेतु वेद मानवमादिताः संशशंसु साधवो राज्ञा खाक्तेतु पुष्पवृष्टया तस्य निर्धरणादीनि सम्पदे तस्य भार्गवा युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितो भवति तुष्टुः मनयोष्टाः कृष्णं तद्गुह्य नामभिः ततस्ते कृष्णहृदयाः कृष्णहृदयाः स्वश्रमान् प्रयुक्नः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाक्वयम् पितरं सान्तयामासे कान्तायं च तपस्विनी पित्रा च अनुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपरितामहं विभुः इति श्रीमद्भागवते महापुराणे नमस्कन्दे। परम् आरोग्यं विद्यारं शरणं देवाल्मीकि गोत्रं
अथ किष्किन्धाकाण्ड ब्रह्मसर्ग सताम पुष्करिणी गत्वा पद्मातुलसीडाकुलां रामसुमतिरुदयदवरुणापाकलेन्द्रियः जगम्बरे सकामसमसम्नः सौमित्रोदमोऽब्रवीते सौमित्रेयसुभदेवम्बावैद्योजमलकविधान् पुट्पुपन्नोर्वोदिते सौविधाविदयितृमैः सौमित्रेयपदमोपायाः कारणं सुभदर्शनो यत्राजिन्तयलाभद्रमासु शीघ्रायुभ मां तु शोकसन्तप्तम् आधयः पीडयन्तु वै भरतस्य दुःखेन वीर्यकारणेन च शोकार्थसमयपम्पः
ప్రాణాలు దేవుని పూర్వాచారతులకు నామ వ్యాఘాత్ కోసం నమాలి తండ్రిగా
शंकराचार्य